ब्रह्मणे नमः। ओम श्री गुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तथा कृपयाविष्टमश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यमुवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विश्वमे समुपस्थितम् अनार्यजुष्टम् अस्वर्ग्यमकीर्तिकरमर्जुन त्रैव्यमास्मकमस्तत्त्वनमितत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठपरं तप। अर्जुन उवाच कथं भीष्महं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि जातावरिसूदन गुरून् हत्वा महानुभावान् श्रेयो भोक्तुं वैच्यमपीह लोके नत्वार्थकामान् सुगुरूनिहैव भुञ्जीय भोगान् चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः ज्ञाने वहत्वा विजिगीषामः ते अवस्थिता प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितां ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नाम् न हे प्रपश्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसतु पृथम् राज्यं सुराणाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशः परन्तप नयोत्सिद्धि गोविन्दमुक्त्वा तौष्णीं तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्याम्नन्वशोचस्त्वां प्रज्ञावादांश्च भाषसे गतासु न कथासु नानुशोचन्ति पण्डिताः न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपाः ऋषियुवन भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरः प्राप्तिः धीरस्तत्र मुह्यति माता स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां तितिक्षस्व भारत येन व्यथयन्ते ते पुरुषं पुरुषस्तथा समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्बुद्धिः येन सर्वमिदं ततं विनाशमव्ययस्यास्य कश्चित् कर्तुमर्हति अन्तवन्ते मे देहा यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य कश्चित् कर्तुम् अनाशिनो प्रमेयस्य तस्मादिध्यस्व भारत नयेन व्यक्तिहन्तारम् यश्चैनं मन्यते हतमुखौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अयो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। ओम तत्सदिति वेदानां नित्यं येन मजमव्ययं घाति यदि हन्तिकम्। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। ಕೇಳಿಸ್ಕೊ ಬಾಯಿ ಮ್ಯಾಮ್ ಏನು ಹೇಳ್ತಾರೆ ಬಾ.